श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। इदानीं समाम्नातपूर्वः इत्येतत् पश्यामः। ध्वनिः समाम्नातपूर्वः इति यदुच्यते तद् विवादास्पदम्। आनन्दवर्धनात् प्राक् भरतमुनिः, भामहः, उद्भटः, वामनः, रुद्रटश्चेति पञ्च प्रमुखाः काव्यशास्त्रप्रवक्तारः बभूवुः। तेषां ग्रन्थेषु ध्वनेः उल्लेखलेशोऽपि न दृश्यते। न च तदतिरिक्तैः काव्यतत्त्वविद्भिः मौखिकरूपेण ध्वनेः आम्नायः पुरा प्रवर्तितः इति वक्तुं युज्यते, नाम वक्तुं न शक्यते इत्यर्थः। तद् परवर्तिभिः अपि तदतिरिक्तैः अपि पञ्चभिः अतिरिक्तैरपि काव्यतत्त्वविद्भिः ध्वनिः न उक्तः। यतः तेन ग्रन्थकृत्सु ज्ञानाभावः, तदतिरिक्तेषु च ज्ञानाधिक्यम् अस्ति इति उक्तं भवति। ग्रन्थगौरवं कथम् एवम् अपोहितुं शक्यते? ध्वन्यालोकात् पूर्वं ध्वनिसिद्धान्तप्रतिपादकः न कश्चिदपि ग्रन्थः श्रूयते। तत् कथं ध्वनिः समाम्नातपूर्वः इत्युच्यते भवता इति प्रश्नः। वैयाकरणाः श्रूयमाणेषु वर्णेषु ध्वनिरिति व्यवहारं कुर्वन्ति। अतः एव वृत्तौ आनन्दवर्धनाचार्येण एवमुक्तं, बुधैः काव्यतत्त्वविद्भिः काव्यस्यात्मा ध्वनिरिति संज्ञितः परम्परया यः समाम्नातः तस्य सहृदयजनमनः प्रकाशमानस्यापि अभावमन्ये जगदुः इति। बुधैः काव्यतत्त्वविद्भिः काव्यस्यात्मा ध्वनिरिति संज्ञितः परम्परया समाम्नातः इत्युक्तम्। व्याकरणगतः ध्वनिः काव्यस्य आत्मा इति कैश्चिदपि न उच्यते। काव्यगतं ध्वनिशास्त्रं व्याकरणगतध्वनिशास्त्रमाधारीकृत्य प्रवर्तमानं सदपि ध्वनेः स्वरूपप्रतिपादने सर्वथा एव भिद्यते। अर्थात् व्याकरणस्य यत् ध्वनितत्त्वमस्ति, स्फोटः इति यद् वर्तते, तदेव वस्तुतः काव्यशास्त्रीयध्वनिसिद्धान्तस्य मूलं भवति। तथापि व्याकरणशास्त्रस्य अभिप्रायेण ध्वनिः अन्यः, काव्यशास्त्राभिप्रायेण तु अन्य एव। यतोहि व्यञ्जकत्वम् उभयत्र भिन्नमेव। व्याकरणे अनित्यः शब्दः व्यञ्जकः, नित्यः शब्दः, स्फोटात्मकः शब्दः व्यङ्ग्य इत्युच्यते। तदेवं तत्र व्यञ्जकोऽपि शब्द एव, व्यङ्ग्यश्चापि शब्द एव। काव्ये पुनः व्यङ्ग्यव्यञ्जकभावे शब्दार्थयोः उभयोरपि सहभावः स्वीक्रियते। तथा भूतानां काव्यतत्त्वविदां कामपि परम्परां ध्वनिकारः अत्र उल्लिखितवान्। तत्रापि तेषु काव्यतत्त्ववित्सु ते एव काव्यतत्त्वविदः। काव्यतत्त्वविदः इति यदुच्यते, काव्यतत्त्वं ये विदन्ति, जानन्ति, ये ध्वनिकारेण उल्लिख्यन्ते काव्यतत्त्वविदः, ये काव्ये शब्दार्थयोः सहभावेन सहैव तत्र व्यञ्जनाव्यापारमपि समादृत्य व्यङ्ग्यार्थस्यैव परं महिमानं समामनन्ति, ते काव्यतत्त्वविदः आनन्दवर्धनस्य अभिप्राये। अत एव बुधैः काव्यतत्त्वविद्भिः इत्यत्र तथा शब्दप्रयोगः कृतः। व्यङ्ग्य
प्रधानस्यैव काव्यस्य ध्वनिः इति नाम भवति। एवमादिरूपेण ध्वनेः समाम्नातपूर्वत्वमपि व्यञ्जनाव्यापारगम्यमेव इति भावः अत्र वर्तते। यद्यपि पूर्ववर्तिनः आचार्याः स्वग्रन्थेषु ध्वनेः उल्लेखं न कृतवन्तः, तथापि काव्ये व्यङ्ग्यव्यञ्जकभावाश्रयणेन ध्वनिरेव काव्यस्य आत्मत्वेन समाम्नातः भवति। यद्यपि काव्ये ध्वनेः साक्षात्कारः सर्वप्रथमम् आनन्दवर्धनेनैव क्रियते, तथापि तत् पूर्वमपि काव्यतत्त्वविदां काचित् एतादृशी परम्परा नूनमेव व्यज्यमाना भवति, यया परम्परया काव्यस्यात्मा ध्वनिरिति समाम्नातः भवति। काव्यस्यात्मा ध्वनिरिति व्यञ्जनया वृत्त्या समाम्नातपूर्वः इत्यर्थः। व्यञ्जनाम् अनादृत्य विलिखितेषु काव्यशास्त्रीयग्रन्थेषु ध्वनेः नाम नागच्छति चेत् कापि हानिः नास्ति। व्यञ्जनां समादृत्य तेषां पुरातनग्रन्थानां पर्यालोचने कृते सति व्यङ्ग्यस्य प्राधान्यात् काव्यस्यात्मा ध्वनिः अवश्यमेव समाम्नातः भवति। व्याकरणस्य ध्वनिसिद्धान्तम् आलोचयतां तत्र शब्दगतां व्यञ्जकताम् अवेक्ष्य शब्दार्थमये काव्ये अपि तथाभूतां व्यञ्जकतां व्यवस्थापयितुं प्रवृत्तानां काव्यतत्त्वविदां परम्परां प्रमाणयितुम् आनन्दवर्धनः ध्वन्यालोके ध्वनिप्रस्थानप्रवर्तने प्रवर्तते। न केवलं व्यङ्ग्यवर्त्मानुयायिनां काव्यतत्त्वविदां नाम तेषामेव परम्परामेव ग्रन्थकृत अवलोकयति इति न, केवलं व्यङ्ग्यवर्त्मानुयायिनां काव्यतत्त्वविदां परम्परामेव ग्रन्थकृत अवलोकयति इति न, सहृदयजनमनस्सु प्रतिष्ठितं ध्वनेः स्वरूपमपि साक्षात्करोति। सहृदयजनमनस्सु प्रकाशमानस्यापि तस्य ध्वनेः यावन्तः अपि विरोधिनः सन्ति, तान् सर्वान् अपि समाकलय्य तत्पक्षेपि ध्वनिं प्रवर्तयितुम् इह ध्वनिविरोधिमतानि अपि समुदारेण वचसा पुरस्करोति आनन्दवर्धनः। अग्रे ध्वनिविरोधिवादान् कथम् आनन्दवर्धनः अत्र प्रस्तौति इति पश्यामः अग्रिमे पाठे।